नमस्कार, अहमस्मि सिद्धिदात्री भारद्वाज, अत्र भवतां भवतीनां च स्वागतं डी डी न्यूज वार्ता प्रसारणेस्मिन्। अथ वार्ताः। प्रधानमंत्री नरेन्द्र मोदी सऊदी अरबस्य यात्रातः प्रत्यावर्तितः। श्रीमोदी भारत सऊदी अरबयोः परस्पर सहभागिता संवर्धनस्य आह्वानम् अकरोत्। देशद्वयोः मिथः पञ्चसन्धयः हस्ताक्षरिताः। प्रधानमंत्रिणा व्यापार निवेश संवर्धन आतंकवाद सामरिक सहयोगादि विषयेषु परिचर्चा कृता। सममेव तेन शिलातैल अक्षय ऊर्जा आधारिक संरचना कृषि इत्यादि क्षेत्रेषु वैदेशिक निवेशस्य आमंत्रण अपि कृतम्। असम पश्चिम बंगालयोः विधानसभा निर्वाचनानां प्रथमचरणस्य मतदानम् अद्य प्रचलिष्यति। असमे पञ्चषष्टि आसनेषु, पश्चिम बंगाले च अष्टादश विधानसभा आसनेषु मतदानं भविष्यति। एतदर्थं पञ्जीकारितेषु नवत्रिंशदुत्तर पञ्चशतं प्रत्याशिषु त्रिचत्वारिंशत् महिलाः अपि सन्ति। निर्वाचनान्यालक्ष्य सुरक्षाप्रबन्धाः दृढीकृताः सन्ति। जम्मू कश्मीरे महबूबा मुफ्ती इत्यस्याः नेतृत्वे अद्य नव प्रशासन संरचना भविष्यति। महबूबा राज्यस्य प्रथमा महिला मुख्यमंत्री पदम् अलिंकरिष्यति। भाजपा दलस्य निर्मल सिंहस्य उपमुख्यमंत्री भविष्यति। अनयोः शपथ ग्रहण समारोहः राजधान्यां जम्मू नगर्याम् आमानयिष्यते। अस्मिन् समारोहे केन्द्रीयो मंत्री वेंकैया नायडू, जितेन्द्र सिंहस्य भाजं भजिष्यतः। विंशतिर्विंशतिः विश्व क्रिकेट चषक स्पर्धायां पुरुषवर्गे महिलावर्गे च वेस्ट इंडीज दलेन विजयश्रीः अधिगता। पुरुषवर्गे इंग्लैंड दलं चतुर्णां क्रीडकानां सुरक्षापूर्वकं, महिलावर्गे च ऑस्ट्रेलिया दलं अष्ट क्रीडकानां सुरक्षापूर्वकं पराभूतम्। संप्रति द्रुतवार्ताः। प्रधानमंत्री श्री मोदी सऊदी अरबस्य राज्ञा अब्दुल अजीज वर्येण तद्देशीय सर्वोत्कृष्ट सम्मानेन बहुमानितः। सम्मानस्यास्य स्थापना आधुनिक सऊदी अरब संस्थापकस्य अब्दुल अजीज अल सऊद इत्यस्य नामना कृतास्ति। प्रधानमंत्री श्री मोदी सऊदी अरबस्य रियाद नगरे टाटा कंसल्टेंसी इति सेवा केंद्रस्य निरीक्षणं कृतवान्। तत्र व्यवसाय प्रक्रिया सेवा केंद्रम् अपि वर्तते, यत्र सर्वाः महिला कर्मकराः एव वर्तन्ते। स्वीये संबोधने प्रधानमंत्री प्रावोचत् यद् विश्वे स्पर्धितुं निज शक्तिः एकत्रीकृत्य अग्रे वर्धनीयम्। अधिकारिणः मोहम्मद तंजीलस्य मृत्यु प्रकरणम् अन्वेषणार्थं राष्ट्रियान्वेषणदलं तस्य गेहं प्राप्तम्। ध्यातव्यमिदं यत् गोलिका प्रहारेणासौ हतः, तस्य अन्तिमः संस्कारः देहल्यां सम्पन्नः। श्रीनगरे राष्ट्रीय प्रौद्योगिकी संस्थाने छात्राणां समूहद्वये संघर्षः सञ्जातः। तेन समुत्पन्नां दुःस्थितिं निभाल्य गृहमन्त्रिणा राजनाथ सिंहेन राज्यस्य राज्यपाल आरक्षिमहानिदेशकाभ्यां घटनायाः विवरणम् अभियाचितम्। ट्वीट सन्देश माध्यमेन विज्ञापितं च यद् विषयेऽस्मिन् परिचर्चा सञ्जाता। अहं छात्रान् आश्वासयामि यत् ते सुरक्षादृशा कदापि चिन्तिताः मा स्युः। सीरिया देशतः चतुर्णां भारतीयानां विमोचन सन्देशं विदेशमंत्री सुषमा स्वराज ट्वीट माध्यमेन प्रदत्तवती। सुषमा स्वराजेन सीरिया देशस्य उपप्रधानमन्त्रिणे धन्यवाद ज्ञापनं कृतम्। युगपदेव अनया अरुणकुमार सैनी, सर्वजीत सिंह, कुलदीप सिंह, जोगा सिंह इत्येतेषां गृह प्रत्यागमनस्य स्वागतं व्याहृतम्। पंजाबस्य उपमुख्यमंत्री सुखवीर सिंह बादलः फरीदकोटस्य एकेन न्यायालयेन निर्वाचने हिंसाचरण प्रकरणे विमुक्तः। ध्यातव्यमस्ति यत् अस्मिन् प्रकरणे षडुत्तर द्विसहस्रतमे वर्षे आरोपाः पञ्जीकारिताः आसन्। देशे ई कॉमर्स वैद्युतिक व्यवसाय उद्योगस्य विवर्धमानां विपणीं विलोक्य प्रशासनं वस्तूनां सेवानां च क्रयणाय पोर्टल व्यवस्थां विकासयति। अनया व्यवस्थया मन्त्रालयः निज आवश्यकतानां उत्पाद सेवानां च कृते अन्तर्जालीय आदेशः अपि प्रदातुं शक्ष्यति।
एशिया प्रशांत दूरसंवेदी प्रौद्योगिकी विषय संगोष्ठ्या आयोजनम अद्य नवदिल्ल्यां भविष्यति। अस्यां संगोष्ठ्यां अमेरिकी अंतरिक्ष समवाय नासा इत्यस्य अध्यक्षः वैज्ञानिकाः अनुसंधानकर्तारश्च भागं भजिष्यन्ति। यूरोपीय संघटन साहमत्यानुसारी ग्रीस देशात् शरणार्थिनां तुर्की देशे प्रत्यावर्तनं प्रारब्धम्। प्रथम चरणे 500 शरणार्थिनः तुर्की देशं प्रयास्यन्ति। पाकिस्तानीय क्रीडकेन शाहिद अफरीदी इत्यनेन 20-20 स्पर्धातः दल प्रमुख पदात् त्यागपत्रं प्रदत्तम्। स्वीये ट्वीट संदेश माध्यमेन अनेन एतत् सूचितम्। वार्ता संस्करणमेतत् सम्पद्यते धुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मंगलम्।